निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। चतुर्सागरपर्यन्तं गोपुरामणि शुभं भवताङ्गिरसः भारस्पत्य भारद्वाजत्रयाश्च प्रवरान्विता भारद्वाजगोत्रप्रधानसूत्रः यजुशाखाध्याय अनन्तकृष्णवर्णेश्वरम् अहमस्मि भो। ध्यानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। स्वतः सिद्धं शुद्धस्फटिकमणि भूभृत्प्रतिभटं सुधासत्रीचीभिर्द्युतिभिरवधातत्रिभुवनम् अनन्तैस्त्रय्यन्तैरनुविहितहेशालहलम् हताशेषवद्यं हयवदनहेश हलहलः प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टिरञ्जनश्रीरपूर्व वक्त्री वेदान् भातुमेवार्जिवक्त्र वागीशाख्यां वासुदेवस्य मूर्तिः विशुद्धविज्ञानघनस्वरूपं विज्ञानमिश्राणवबद्धदीक्षं दयानिधिं देहमृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये। अपौरुषेरैरपि वाक्प्रपञ्चैः अध्यापिते भूतिमदृष्टपारां स्फुरन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथकटाक्षणीयः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेश्यैः मन्दो भविष्यन्नियतं विरिञ्चो वाचां निदेवञ्चितभागधेयः दैत्यापनीतान्दयैव भूयोऽपि अध्यापयिष्यो निगमान्न चेत्त्वं वितर्कढोलां व्यवधूय सत्त्वे बृहस्पतिर्वर्तयसे यतस्त्वं तेनैव देवत्रदशेश्वराणाम् अस्पृष्टडोलायितमाधिराज्यम् अग्नौ समिद्धार्चिषि सप्तदन्तोः आतस्तिवान् मन्त्रमयं शरीरम् अखण्डसारैर् हविषां प्रदानैः आप्यायनं व्योमसदां विदत्से यन्मूलमीदृक्प्रतिभार्ति तत्त्वं यामूलमाम्नां यमहार्द्रहाणां तत्त्वेन जानन्ति निषिद्धसत्त्वाः तामक्षरामक्षरमातृकां त्वाम् अव्याकृतव्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां त्वदुपज्ञवाचः मुग्धेन्दुनिष्यन्धविलोपनीयां मूर्तिं तवानन्दसुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः मनोगतं पश्यति यः सदा त्वं मनीषिणां मानसराजहंसं स्वयं पुरोभावविभादभाजः किं कुर्वते तस्य गिरो यतार्हम् अपि क्षणार्थं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैर्मयूकैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवद्यानि सुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दतुमङ्कुरन्तं स्वामिन् प्रतीच हृदयेन धन्याः त्वद्ध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोभिमन्तः पयोभिरक्ष्णां परिवाहयन्ति
स्वैरानुभावाः स्वधीनभावाः समृद्धवीर्याः स्वधनुग्रहेण विपश्चितो नाथ तरन्ति माया वैहारिकीं मोहनपिञ्चिकान्ते प्राग्निर्मितानां तपसां विपागाः प्रत्यग्रनिःश्रेयससम्पदो मे समेदिशिं रंस्तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजकणानां भूयान् प्रसादो मयि नाथ भूयात् परिस्फुरन्नो पुरचित्रभानु प्रकाशनिर्धूततमोऽनुषङ्गां पदद्वयीं ते परिचिन्महिन्तः प्रबोधराजीव विभातसन्ध्यां त्वत्किङ्करालङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनूपुरन्ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभादशास्तान् सन्धुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रमधुरं करन्ते चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नातत्करं त्वदीयं ज्ञानामृतोदञ्चनलम्पटानां लीलाघटीयन्त्रमेवाश्रितानां प्रबोधसिन्धोररुणैः प्रकाशैः